எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராம் இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்துல 17 ரூபாயிலேருந்து ஆரம்பிச்சு நட்சத்திர காணிக்கைன்னு ஆரம்பிச்சு அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அனுப்பிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதுல எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே ஹர ஹர மகாதேவ. अथ प्रथमाष्टके सप्तमोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। द्वे विरूपे द्वे इति द्वे विरूपे चरतः, विरूपे इति विरूपे चरतस्वर्थे, स्वर्थे अन्यान्या, स्वर्थे इति सुअर्थे अन्यान्या वत्सम्, अन्यान्येत्यन्या अन्या वत्समुपधापयेते, धापयेते इति धापयेते। हरिरन्यस्याम् अन्यस्याम् भवति, भवति स्वधावान्, स्वधावान् शुक्रः, स्वधावानिति स्वधावान् शुक्रो अन्यस्याम्, अन्यस्याम् तदृशे, तदृशे सुवर्चाः, सुवर्चा इति सुवर्चाः। दशेमम् इमम् त्वष्टुः, त्वष्टुर्जनयन्त, जनयन्त गर्भम्, गर्भमतन्द्रासः, अतन्द्रासो युवतयाः, युवतयो बिभ्रत्रम्, बिभ्रत्रमिति विभ्रत्रम्। तिग्मानीकम् स्वजाशसम्, तिग्मानीकमिति तिग्मानीकम् स्वजाशसम् जनेषु, स्वजाशसमिति स्वजाशसम् जनेषु। विरोचमानम्, विरोचमानम् परि, विरोचमानमिति विरोचमानम् परीषीम्, सीम् नजन्ति, नजन्तीति नजन्ति। त्रीणि जाना, जाना परि, परिभूषन्ति, भूषन्त्यस्य अस्य समुद्रे, समुद्र एकम्, एकम् दिवि, दिव्येकम् एकामप्सु, अप्स्वित्यपुसु। पूर्वामनु अनुप्रदिशम्, दिशम् पार्थिवानाम्, पार्थिवानाम् ऋतून्, ऋतून् प्रशासहत्, प्रशासद्वि, प्रशासदिति प्रशासहत्। विदाधौ दधावनुष्ठो, अनुष्ठित्यानुष्ठो। क इमम्, इमम् वाह वो निन्यम्, निन्यमाचीकेत, आचीकेत। चिकेत वत्सः, वत्सो मातृः, मातृर्जनयत, जनयत स्वधाभिः, स्वधाभिरिति स्वधाभिः। बह्वीनाम् गर्भाः, गर्भो अपसाम्, अपसामुपस्थात्, उपस्थान् महान्, उपस्थादित्युपस्थात्। महान् कविः, कविर्निः निश्चारति, चरति स्वधावान्, स्वधावानिति स्वधावान्। आविष्ट्यो वर्धते, आविष्ट्ययत्याविहित्याः वर्धते। चारुः, चारुरासु, आसु जिह्मानाम्, जिह्मानामूर्ध्वः, ऊर्ध्वस्वजाषाः, स्वजाषा उपस्थे, स्वजाषा इति स्वजाषाः। उपस्थयत्युपस्थे, उभे त्वष्टुः,
उभे इत्युभे त्वष्टुर्बिभ्यतुः बिभ्यतुर्जायमानात् जायमानात् प्रतीची प्रतीची सिंहम् प्रतीची इति प्रतीची सिंहम् प्रति प्रतिः जोषयेते जोषयेते इति जोषयेते उभे भद्रे उभे इत्युभे भद्रे जोषयेते भद्रे इति भद्रे जोषयेते न जोषयेते इति जोषयेते न मेने मेने गावाः मेने इति मेने गावो न वाश्राः वाश्रा उपः तस्थुः तस्थुरेवैः एवैरित्येवैः सदक्षाणाम् दक्षाणाम् दक्षपतिः दक्षपतिर्बभूव दक्षपतिरिति दक्षपतिः बभूवाञ्जन्ति अञ्जन्ति यम् दक्षिणतः दक्षिणतो हविर्भिः हविर्भिरिति हविः उद्ययमीति यमीति सवितेव सवितेव बाहु सवितेवेति सविता इव बाहु उभे बाहु इति बाहु उभे सिचौ उभे इत्युभे सिचौ यतते यतते भीमः भीमरुञ्जन् रुञ्जन्नित्यञ्जन् उच्छुक्रम् शुक्रमत्कम् मत्कामजते अजते सिमस्माहत् सिमस्मान्नवा नवा मातृभ्यः मातृभ्यो वसहना मातृभ्यजते मातृभ्याः वसहना जहाति जहातीति जहाति त्वेषम् रूपम् गृह्णते गृणत उत्तारम् उत्तारम् यत् उत्तारमित्युत्तरम् यत्सम्पृञ्चानः सम्पृञ्चानः सदाने सम्पृञ्चानजति सम्पृञ्चानः सदाने गोभिः गोभिरद्भिः अद्भिरित्यद्भिः कविर्बुध्नम् परिः मर्मृज्यते धीः सा देवता आता समितिः देवतातेति देवता आता समितिर्बभूव समितिरिति साम्इतिः बभूवेति बभूव गुरुते ते त्रयः पर्येति येति बुद्धम् विरोचमानम् महिषस्य विरोचमानमिति विरोचमानम् महिषस्य धामेति धाम विश्वेभिरग्ने अग्ने स्वजाशोभिरिद्धः स्वजाशोभिरिति स्वजाशःभिः इद्धोदब्धेभिः अदब्धेभिः पायुभिः पायुभिरिति पायुभिः अस्मानित्यस्मान् धन्वन् स्रोतः कृणुते घातुमूर्मिम् शुक्रैरोर्मिभिः ऊर्मिभिरित्योर्मिभिः अभिनक्षति क्षामिति क्षाम् विश्वासनानि जठरेषु धत्तेऽन्तः अन्तर्नवासु चरति प्रसूष्विति प्रसूषु एवानाः नो अग्ने समिधा आवृधानः समिधेति संविधा वृधानो पावकश्रवासे विभाहि भाहीति भाहि तन्नो मित्रो वरुणो मामहन्तावदेतिः सिन्धः पृथिवी उतद्यौः स प्रत्नथा सहसा प्रत्नथेति प्रत्नथा सहसा जायमानः सद्यः काव्यानि बट् बलाधत्त अधत्त विश्वेति विश्वा आपश्च च मित्रम् धिषणा च साधन् देवा अग्निम् धारयन् द्रविणोदामिति द्रविणः ताम् स पूर्वाया निविदा
निविदा कव्यता निविदेति निविदा कव्यतायोः आयोरिमाः इमाः प्रजाः प्रजाः जनयत् प्रजा इति प्रजाः अजनयन्मनूनाम् मनूनामिति मनूनाम् विवस्वाता चक्षसा चक्षसा द्यामपः अपश्च च देवाः देवा अग्निम् धारयन्त्रविनोताम् तमीलत ईलत प्रथमम् यज्ञसाधम् विशाः यज्ञसाधमिति यज्ञसाधम् विश आरीः आरीराहूतम् आहूतमृञ्जसानम् आहूतमित्याहूतम् रञ्जसानमित्यञ्जसानम् ऊर्जः पुत्रम् भरतम् सृप्रदानुम् देवाः सृप्रदानुमिति सृप्रदानुम् देवा अग्निम् धारयन्त्रविनोदाम् मातरिष्वा पुरुवारः पुष्टिर्विदत् पुरुवारः पुष्टिरिति पुरुवारः पुष्टिः विदद्गातुम् तनहजाय स्वर्विदिति स्वः वित् विशाम् गोपा जनिता रोदस्योर्देवाः देवा अग्निम् धारयन्त्रविनोदाम् नक्तोषसा वर्णम् नक्तोषसेति नक्तोषसा आमेम्या आने धापयेते आमेम्या आने यत्यामेम्या आने धापयेते शिशुम् धापयेते इति धापयेते शिशुमेकम् समीची इति सामीची यावाक्षामा रुक्मः रुक्मो अन्तः विभाति देवा अग्निम् धारयन्त्रविनोदाम् राजो बुध्नः सङ्गमानो वसूनाम् सङ्गमान इति सङ्गमानः वसूना यज्ञस्य केतुर्मन्मसाधानः मन्मसाधानो वेः मन्मसाधान इति मन्मसाधानः वेरिति वेः अमृतत्वम् रक्षामानासः अमृतत्वमित्यामृतत्वम् रक्षामानासयेनम् एनम् देवा अग्निम् धारयन्त्रविनोदाम् नूच च पुरा च सदहनम् रयीणाम् जातस्य च जायमानस्य च क्षामिति क्षाम् सदश्च च गोपाम् भवातश्च च भूरेर्देवाः देवा अग्निम् धारयन्त्रविनोदाम् द्रविणोदा द्रविणोदा इति द्रविणः ताः द्रविणसस्तुरस्य द्रविणोदाः द्रविणोदाः सनहरस्य द्रविणोदा इति द्रविणः ताः सनहरस्य यंसदिति यंसत् द्रविणोदा वीरवहतीम् द्रविणोदा इति द्रविणः ताः वीरवातीमिषम् वीरवातीमिति वीरवहतीम् इषन्नः नो द्रविणोदाः द्रविणोदा रासते द्रविणोदा इति द्रविणः ताः रासते दीर्घमायुः आयुरित्यायुः येवानो अग्ने समिधा आपृधानो रेवत्वा आपकश्रवासे विभाहि तन्नो मित्रो वरुणो मामहन्तामरेतिः सिन्धुः पृथिवी उतद्यौः अपहनः न शोषोचदघम् अघमग्ने शुशुद्ध्या रयिमिति रयिम् अपानः शोषोचदघम् सुक्षेत्रिया सुगातुया सुक्षेत्रियेति सुक्षेत्रिया सुगातुया वासूया सुगातुयेति सुगातुया वसूया च वसुयेति वसुया च यजामः इति यजामहे अपानः शोषोचदघम् प्रयत् यद्भन्दिष्ठः
बन्धिष्ठ येषाम् येषाम् प्रास्माका आसः अस्माका आसश्च सूरजाः सूरज इति सूरजाः अपानश्रोषोचदघम् प्रयत् यत्ते ते अग्ने सूरजाः सूरजो जायेमहि प्रते ते वजमिति वजम् अपानश्रोषोचदघम् प्रयत् यदग्नेः सहस्वतो विश्वताः विश्वतो यन्ति भानवाः भानवयति भानवाः अपानश्रोषोचदघम् त्वम् हि विश्वतो मुख विश्वताः विश्वतो मुखेति विश्वतः मुख विश्वतः परिभूरसि परिभूरिति परिभूः असीत्यसि अपानश्रोषोचदघम् विशो नः नो विश्वतो मुख विश्वतो मुखाति विश्वतो मुखेति विश्वतः मुख अति नावेव पारज नावेवेति नावा इव पारयेति पारज अपानश्रोषोचदघम् सनाः नः सिन्धुमिव नावजा सिन्धुमिवेति सिन्धुम् इव नावजाति अतिः पर्षा स्वस्तजे इति स्वस्तजे अपानश्रोषोचदघम् वैश्वानरस्य सुमतौ सुमताविति सुमतौ श्याम राजा हि कम् भुवनानामभिश्रीरित्यभिश्रीः इतो जातो विश्वामिदम् चष्टे वैश्वानरो यतते सूर्येणेति सूर्येण पृष्टो दिवि पृष्टो अग्निः पृथिव्याम् पृष्टो विश्वा ओषाधीराविवेश विवेशेति विवेश वैश्वानरः सहसा पृष्टो अग्निः सह सनाः नो दिवासः स रिषः पातु नक्तमिति नक्तम् वैश्वानरतव तव तत्सत्यमस्तु अस्मान् रायो मघवानः सदन्तामिति मघवानः सदन्तामिति सदन्ताम् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः जातवे एतसे सुनवाम जातवे एतस इति जातवे एतसे सुनवाम सोमः परातीयतः अरातीयतोनि अरातियतगित्यरातीयतः विदाहाति दहाति वेदाः वेद इति वेदाः सनाः नः परिषदति अति दुर्गानि विश्वा दुर्गानीति दुर्गानि विश्वा नावेव सिन्धुम् नावेवेति नावा इव सिन्धुम् दुरिताति दुरितेति दुहिता अग्निरित्यग्निः स यः यो वृषा वृष्ण्येभिः समोऽकामः समोऽका इति समोऽकाः महो दिवः पृथिव्याश्च सम्राटिति सम्राट् सतेन सत्त्वा हव्याः सतेन सत्त्वेति सतेन सत्त्वा हव्यो भरे एषु मरुत्वा अन्नः नो भवत्विन्द्राः इन्द्र ऊतीत्यूती यस्यानाप्तः अनाप्तः सूर्यस्येव यामाः सूर्यस्येवेति सूर्यस्य इव यामो भरे वृत्रः भरे इति भरे वृत्रः शुष्माः वृत्रहेति वृत्रः शुष्मो अस्तीत्यस्ति वृषन्तमः सखीभिः वृषन्तम इति वृषन्तमः
सखेभिः स्वेभिः सखीभिरिति सखिभिः स्वेभिरेवैः ये वैर्मरुत्वान् मरुत्वान्नो भवत्विन्द्र ऊती दिवो न यस्य रेतासः रेतासो दुघा आनाः पन्था आसः पन्था आसो यन्ति शवसापहरीताः अपारीता इत्यपारीताः तरद्वे एषाः सासहिः तरद्वे एषा इति तरद्वे एषाः सासहिः पौंस्येभिः ससहिरिति ससहिः पौंस्येभिर्मरुत्वान्नो भवत्विन्द्र ऊती सो अङ्गीरोभिः अङ्गीरोभिरङ्गीरस्तमः अङ्गीरोभिरित्यङ्गीरःभिः अङ्गीरस्तमोऽभूत् अङ्गीरस्तमयत्यङ्गीरः तमः भूदृशा वृषाभिः वृषाभिः सखेभिः वृषाभिरिति वृषभिः सखेभिः सखेभिरिति सखेभिः सखा सन्निति सन् रग्मिभिरिद्रग्मिभिः रग्मी गातुभिः गातुभिर्ज्येष्ठाः गातुभिरिति गातुभिः ज्येष्ठो मरुत्वान्नो भवत्विन्द्र ऊती स सोनुभिः सोनुभिरिति सोनुभिः न रुद्रेभिः रुद्रेभिर्रुद्ध्वा नृषाह्ये सा सह्वान् नृसह्य इति नृसह्ये सा सह्वान् अमित्रान् ससह्वानिति ससह्वान् अमित्रानित्यमित्रान् सनीलेभिश्रवस्यानि सनीलेभिरिति सा नीलेभिः शवस्यानि तूर्वन् मरुत्वान्नो भवत्विन्द्र ऊती समञ्युमीः मञ्युमे समदहनस्य मञ्युमेरिति मञ्युमीः समदहनस्य कर्ता समदहनस्येति समदहनस्य कर्ता अस्माकेभिर्नृभिः नृभिः सूर्यम् नृभिरिति नृभिः सूर्यम् सनदिति सनद् अस्मिन्नहन् सत्पातिः पुरुहूतः सत्पातिरिति सत्पातिः पुरुहूतो मरुत्वान् पुरुहूत इति पुरुहूतः मरुत्वान्नो भवत्विन्द्र ऊती तमूतजाः ऊतजो रणयन् शूरासातौ तम् शूरासाताविति शूरसातौ तम् क्षेमस्य क्षितजाः कृण्वतत्रामिधित्राम् स विश्वस्य करुणस्येषे ईश एकाः एको मरुत्वान्नो भवत्विन्द्र ऊती अप्सन्त शवासः शवः स उत्सवेषु नराः उत्सवेष्वित्युत्सवेषु नरो नरमवासे तम् धनाजेति धनाय सो अन्धे चित्तमहसि ज्योतिः ज्योतिर्विदन्मरुत्वान्नो भवत्विन्द्र ऊती स सव्येन यमति व्राधातश्चित् चित्सः स दक्षिणे सङ्गृभीता कृतानि सङ्गृभीतेति सङ्गृभीता कृतानीति कृतानि स कीरिणा चित्सनीता धनानि मरुत्वान्नो भवत्विन्द्र ऊती स ग्रामेभिः सनीता सह रथेभिर्विदे विश्वाभिः कृष्ट्यभिरिति कृष्टेभिः वा अद्येत्यद्य स पौंस्येभिरभिभूः अभिभूरित्यभिभूः अशस्तिर्मरुत्वान्नो भवत्विन्द्र ऊती स जामिभिरिति जामिभिः यत्समजाति मीढे समजातीति समजाति मीढे जामिभिः अजामिभिर्वा अजामिभिरित्यजामिभिः वा पुरुहूत एवैः
पुरुहूत इति पुरुहूतः एवैरित्येवैः अपान्तोकस्य तोकस्य तनायस्य देशे मरुत्वान्नो भवत्विन्द्र ऊती स वज्रभृत् वज्रभृदिति वज्रभृत् दस्युः भीमः दस्युहेति दस्युः भीम उग्रः सहस्राचेताः शतनीथः सहस्राचेता इति सहस्राचेताः शतनीथर्भा शतनीथ इति शतनीथः कृर्भेत्युर्भा चम्रीशो न शपहसा पाञ्चजन्यो मरुत्वान् पाञ्चजन्य इति पाञ्चजन्यः मरुत्वान्नो भवत्विन्द्र ऊती तस्य वज्रः क्रन्दति स्मत्स्वर्षाः स्वर्षादिवः स्वस्सा इति स्वाः दिवो न त्वेषो रवथः शिमीवानिति शिमीवान् तम् सहजन्ते सनजाः सनजस्तम् तम् धनानि मरुत्वान्नो भवत्विन्द्र ऊती यस्याजस्रम् शवसा मानमुक्थम् परिभुजद्रोदसी परिभुजत् रोदसी विश्वताः रोदसी इति रोदसी विश्वतः सीमिति पारिषत्क्रतुभिर्मन्दसानः क्रतुभिः मन्दसानो मरुत्वान्नो भवत्विन्द्र ऊती न यस्य देवाः देवता न मर्ता आपाः आपश्चन शपासः शवासो अन्तमापुः आपुरित्यापुः स प्ररिक्वा त्वक्षसा प्ररिक्वेति प्ररिक्वा त्वक्षसा क्ष्मो दिवश्च मरुत्वान्नो भवत्विन्द्र ऊती रोहिच्छ्यावा सुपदम् शुर्ललामीः सुमदम् शुरिति सुमत् अंशुः ललामीर्द्युक्षा राय रुद्राश्वस्येत्युज्राश्वस्य वृषन्वन्तम् बिभ्रति वृषन्वन्तमिति वृषन्वन्तम् बिभ्राति धूर्षुरथम् धूस्विति धूस्व रथम् चिकेतनाहूषीषु भिक्षुविति भिक्षु एतत्यत्ते त इन्द्रवृष्णे उक्थम् वार्षागिरा गृह्णन्ति राधाः राध इति राधाः रज्राश्वः प्रष्टिभिः रज्राश्वयत्यज्र अश्वः प्रष्टिभिरम्बरीषाः प्रष्टिभिरिति प्रष्टिभिः अम्बरीषः सह देवो भजमानः सह देव इति सह देवः भजमानः सुराधा इति सुराधाः दस्योच्छिम्योंश्च च पुरुहूत एवैः पुरुहूत इति पुरुहूतः एवैर्हत्वा पृथिव्याम् शर्वाणि बर्हीदिति बर्हीत् सनत्क्षेत्रम् सखेभिः श्वकेभिरिति सखेभिः श्वित्येभिः सनत्सूर्यम् सनादपः अपः सुवज्र इति सुवज्राः विश्वाहेन्द्राः इन्द्रो अधिवक्ताराः अधिवक्तेत्याधिवक्ता नो अस्त्वपहरिःकृताः अपहरिःकृताः सनुजावा अपहरिःकृतायत्यपहरिःकृताः वाजमिति वाजम् तन्नो मित्रो वरुणो वा महन्तापतेतिः सिन्धुः पृथिवी उदद्यौः प्रबन्दिने पितुमदर्चत पितुमदिति पितुमत् अर्चतापचाः वचो यः कृष्णगर्भाः निरहन्
कृष्णगर्भा इति कृष्णगर्भाः निरहन् ऋजुष्वहना निरहन्निति निः अहन् ऋजुष्वने त्रिजुष्वहना अवस्यभो वृषाणम् वृषाणम् वज्रः रक्षितम् मरुत्वन्तम् वज्रः रक्षितमिति वज्रदक्षिणम् मरुत्वन्तम् सख्याय हवामहे इति हवामहे यो व्यंसम् जाहृषानेन व्यंसमिति अंसम् जाहृषानेन मञ्जुना जहृषानेनेति जहृषानेन मञ्जुना यः शम्बारम् यः यो अहन् विप्रुमव्रतम् अव्रतमित्यव्रतम् इन्द्रो यः शुष्णामशुषम् अशुषन्नि न्यावृणम् मरुत्वन्तम् अवृणगित्यवृणग मरुत्वन्तम् सख्याय हवामहे यस्य द्यावा पृथिवी पौंस्यम् द्यावा पृथिवी इति द्यावा पृथिवी पौंस्यम् महद्यस्य व्रते वरुणो यस्य सूर्य इति सूर्याः यस्येन्द्रस्य सिन्धावः सश्चाति व्रतम् मरुत्वन्तम् सख्याय हवामहे यो अश्वानायः यो गवाम् गोपातिरिति गोपातिः वशीयः य आरितः कर्मणि स्थिरः कर्मणीति कर्मणि स्थिर इति स्थिरः वीलोश्चित् चिदिन्द्राः इन्द्रोजः यो असुन्वतो वधो मरुत्वन्तम् सख्याय हवामहे यो विश्वस्य जगहतः प्राणतः पतिर्यः यो ब्रह्मणे प्रथमो गा अविन्ददित्यविन्दत् इन्द्रो यः यो दस्योऽङ्गधारान् अवातिहिरन्मरुत्वन्तम् अवातिरदित्यादिहिरत् मरुत्वन्तम् सख्याय हवामहे यः हव्यो यः यश्च भीरुभिर्यः भीरुभिरिति भीरुभिः यो धावद्भिर्हूयते धावद्भिरिति धावद्भिः हूयते यः यश्च जिग्युभिरिति जिग्युभिः इन्द्रयम् यम् विश्वा भुवनाभिसन्दधुः सन्दधुर्मरुत्वन्तम् सन्दधुरिति सन्दधुः मरुत्वन्तम् सख्याय हवामहे रुद्राणामेति एति प्रतिशा विचक्षणः प्रतिशेति प्रादिशा विचक्षणो रुद्रेभिः विचक्षण इति विचक्षणः रुद्रेभिर्योषा तनुते पृथुद्रजाः द्रज इति द्रजाः इन्द्रम् मनीषा अभ्यर्चते श्रुतम् मरुत्वन्तम् सख्याय हवामहे यद्वा मरुत्वः परमे सधस्थे यत् सधस्थ इति सधास्थे यद्वा वावमे वृजने मादया आसे इति मादया आसे अत आयाहि याह्यध्वरन्नाह नो अच्छा त्वाया हविः त्वायेति त्वाया हविष्यः क्रमा सत्यराध इति सत्यराधः त्वायेति त्वाया इन्द्रसोमम् सुषुमा सुषुमेति सुषुमा सुदक्षेति सुदक्ष त्वाया हविष्यः क्रमा ब्रह्मवाहः इति ब्रह्मवाहः अथा आनियुत्वः सगानो मरुद्भिः सगान इति सगानः मरुद्भिरस्मिन् मरुद्भिरिति मरुद्भिः
अस्मिन् यज्ञे बर्हिषि मारयस्व मारयस्वेति मारयस्व हरिभिर्ये हरिभिरिति हरिभिः ये ते इन्द्रपि विश्यस्व स्यस्व शिप्रे इति शिप्रे विसृजस्व धेने इति धेने त्वा सुशिप्रहरायः सुशिप्रेति सुशिप्र हरायो वहन्तूषन् हव्यानि प्रतिहिनः नो जुषस्वेति जुषस्व मरुत्स्तोत्रस्य मरुत्स्तोत्रस्येति मरुत्स्तोत्रस्य वृजनस्य गोपा भयमिन्द्रेण सनुजाम वाजमिति वाजम् तन्नो मित्रो वरुणो मामहन्तामते सिन्धुः पृथिवी उतद्योः इमान्ते धिजम् प्रभारे भरे महो महीमस्य अस्य स्तोत्रे धिषणायते यत्ते आनजे इत्यानजे तमुत्सवे उत्सव इत्योत्सवे च प्रसवे च प्रसवयति प्रसवे च सासहिमिन्द्रम् ससहिमिति ससहिम् इन्द्रम् देवासः शवासा मदन्नो अन्वित्यनो अस्य श्रवो नद्याः सप्त बिभ्रति द्यावाक्षावा पृथिवी दर्शतम् वपुः अस्मे सूर्याचन्द्रमसा अस्मेदित्यस्मे सूर्याचन्द्रमसा अभिचक्षे अभिचक्षयत्याभिचक्षे श्रद्धे कमिन्द्र चरतो विदर्तुरमिति विदर्तुरम् तम् स्मा रथम् मघवन्निति मघवन् प्राव अवसातये जैत्रम् यन्ते ते अनुमदाम सङ्गमे अनुमदामेत्यानुमदाम सङ्गमयति सङ्गमे आजानाः न इन्द्रमनसा पुरुष्टुतत्वायद्भ्यः पुरुस्तुतेति पुरुस्तुत त्वायद्भ्यो त्वायद्भ्यजति त्वायद्भ्यः मघवन् मघवन्निति मघवन् शर्मा यच्छ न यतिः नः वयम् जयेम त्वजा युजावृतमस्माकमंशम् अंशमुत् उरहव भरे भरे अस्मभ्यामिन्द्रवरीवः सुखम् कृधि सुखमिति सूत्रम् कृधि शत्रूणाम् मघवन् मघवन्निति मघवन् वृष्ण्या रुजेति रुजा नानाहि हित्वा हवमाना जना इमे धनानाम् धर्तरवासा विपन्यवाः अस्माकम् स्मा रथमातिष्ठ सातये जैत्रम् हि इन्द्रनिभृतम् मनः निभृतमिति निभृतम् मनस्तव तवेति तव गोचिता बाहू गोचितेति गोचिता बाहू अमिहितक्रतुः बाहू इति बाहू अमिहितक्रतुः शिवः अमिहितक्रतुरित्यमिहितक्रतुः शिवः कर्मन् शतमोतिः कर्मन्निति कर्मन् शतमोतिः खजङ्करः शतमोतिरिति शतम् ऊतिः खजङ्कर इति खजङ्करः अकल्पचन्द्राः इन्द्रः प्रतिमानमोजसा प्रतिमानमिति प्रतिमानम् ओजसाथ
अथा जनाः जनावि विह्वायन्ते वयन्ते शिशासवाः शिशासवयते शिशासवाः उत्ते ते शतात् शतान्मघवन् मघवन्नुत् मघवन्निते मघवन् उच्च च भूयासः भूयास उत्सहस्रात् सहस्रात् त्रिरिचे त्रिरिचे कृष्टिषु कृष्टिषु श्रवाः श्रव इति श्रवाः अमात्रम् त्वाधिषणाः तित्विषे तित्विषे मही मह्यथा अथा आवृत्राणि वृत्राणि जिघ्नसे जिघ्नसे पुरन्दर पुरन्दरेति पुरन्दर त्रिविष्टिधातु प्रतिपादम् त्रिविष्टिधातु प्रतिपादमोजासः प्रतिपादमिति प्रतिपादम् ओजासस्तिस्रः तिस्रो भूमीः भूमिर्नृपते नृपते त्रीणि नृपत इति नृपते त्रीणि रोचना रोचनेति रोचना अतीतम् इदम् विश्वम् विश्वम् भुवानम् भुवानम् ववक्षिथा ववक्षिथा शत्रुः अशत्रुरिन्द्र इन्द्रजनुषा जनुषा आसनात् सनादासि असीत्यासि त्वाम् देवेषु देवेषु प्रथमम् प्रथमम् हवामहे हवामहे त्वम् त्वम् बभूथ बभूथ प्रधानासु प्रधानासु सासहिः ससहिरिति ससहिः सेवम् इमन्नाः नः कारुम् कारुमुपमन्युम् उपमन्युमुद्भिदम् उपमन्युमित्युपमन्युम् उद्भिदमिन्द्राः उद्भिदमित्युद्भिदम् इन्द्रः कृणोतु कृणोतु प्रसवे प्रसवे रथम् प्रसवयति प्रसवे रथम् पुरः पुर इति पुरः त्वञ्जीगेथ जिगेथ न धना धना रुरोधित रुरोधितार्भेषु अर्भेष्वाजा आजा मघवन् मघवन्महत्सु मघवन्निते मघवन् महत्सु च महत्सु ते महत्सु चेतिः च त्वामुग्रम् उग्रमवासे अवासे संशीशीमसि शिशीमस्यथ अथा आनः न इन्द्र हवहनेषु हवहनेषु चोदय चोदयेति चोदय विश्वाहेन्द्रो अधिवक्तानो अस्तु वारिःकृताः स्वनयामवाचम् तन्नो मित्रो वरुणो मामहन्तामदेति सिन्धुः पृथिवी उदद्यौः तत्ते त इन्द्रियम् परमम् पराचैः पराचैरधा आरयन्त अधा आरयन्त कवयाः कवयः पुरा पुरेदम् इदमितीदम् क्षमेदम् इदमन्यत् अन्यद्दिवि दिव्या अन्यत् अन्यदस्य अस्य समीः पृच्छ्यते ईमिति पृच्छ्यते समनेव केतुः समनेवेति समना इव केतुरिति केतुः सधा आरयत् धारयत् पृथिवीम् पप्रथात् पप्रथच्च वज्रेण हत्वा निरपः अपः सहसर्ज ससर्जेति ससर्ज अभिनद्रोहितम् वि व्यहन् व्यंसम् मघवांसमिति विंसम् मघवाशतीभिः मघवेति मघवा श्रुतीभिरिति श्रुतीभिः जातूभर्मा श्रद्दधानः जातूभर्मेति जातूभर्मा श्रद्दधान ओजाः श्रद्दधानजति श्रद्दधानः ओजः पुराः पुरो भिन्दन्नः चरत् भिन्दन्निति भिन्दन् अचरद्वि विदासीः दासीरिति दासीः विद्वान् वज्रिन्दस्यावे हेतिमस्य अस्यार्यम् सहो वर्धया द्युम्नमिन्द्रेति इन्द्र तदूचुषे मानुषे इमा युगानि कीर्तेन्यम् मघवा नाम मघवेति मघवा नाम बिभ्रत् उपप्रजन्दस्य हत्याय उपप्रजन्नित्योपप्रजन् दस्य हत्याय
दस्युहत्याजेति दस्युहत्याय वज्रीयत् यद्धा असूनुः सूनुश्रवासे श्रवासे नामः दधे दध इति दधे तदस्य अस्येदम् पश्यता भूरि पुष्टम् षदिन्द्रस्य धत्तन वीर्यायेति वीर्याय सगाः गा अविन्दत्सः सो अविन्ददश्वान् सः स ओषाधीः सः सो अपः सः वनानीति वनानि भूरि कर्मणे वृषभाय भूरि कर्मण इति भूरि कर्मणे वृषभाय वृष्णे सत्यशुष्माय सुनवाम सत्यशुष्मायेति सत्यशुष्माय सुनवाम सोममिति सोमम् य आदृत्य परिपन्थीव आदृत्येत्यादृत्य परिपन्थीव शूराः परिपन्थीवेति परिपन्थी इव शूरो यद्वनः अयद्वनो विभदन्नेति बिभदन् एति वेदाः वेद इति वेदाः तदिन्द्र वीर्यम् प्रेवेति इव वीर्यम् चकर्थ यत् ससन्तम् वज्रेणाबोधजो अहिमित्यहिम् अनुत्वा पत्नीर्हृषितम् वयश्च विश्वे देवासाः देवासो अमदन्ननो अनुत्वा त्वेदित्वा शुष्णम् विप्रुम् कुजावम् वृत्रमिन्द्र यदा अबाधीर्वि विपुराः पुरः शम्बारस्येति शम्बारस्य तन्नो मित्रो वरुणो वामहन्तामते सिन्धुः पृथिवी उदद्यौः योरिष्टे तदिन्द्र निषते अकारि निषदयति निषते अकारितम् तमानि आनि निषीद सीदस्वानः स्वानो नार्वा अर्वेत्यर्वा विमुच्यावजाः विमुच्येति विमुच्य वजो अपसाजाश्वान् अपसाजेत्यवसाज अश्वान् दोषावस्तोर्वहीयसः प्रपित्वे प्रपित्वे ओयित्यो ये नराः नर इन्द्रमूतये गुर्नो नोचीत् चित्तान् सद्यो अध्वानो जगम्यादिति जगम्यात् देवासो मन्युम् दातस्य श्चम्नन्ते तेनाः न आवक्षन् वक्षन् सुविताय वर्णमिति वर्णम् अवत्मना भरते केतः वेदा इति केतः वेदाः अवत्मना भरते फेनमुदन्नित्युदन् क्षीरेण स्नातः कुजहवस्य योषे हते इति योषे हते इति हते ते स्याताम् ते इति ते स्याताम् प्रपने शिफा आजा इति शिफा आजाः युजोपनाभिः नाभिरुपहरस्यायोः पूर्वाभिस्तिरते राष्टिशूराः शूर इति शूराः अञ्जसी कुलिशी वीरपत्नी पजाः वीरपत्नीति वीरपत्नी पजो हिन्वाना उदभिर्भरन्ते उदभिरित्युदभिः भरन्त इति भरन्ते प्रदियत् यत्स्यानीथा नीथादर्शि
अदर्शितस्योः दस्योरोकाः ओको नाच्छा अच्छा सदहतं जानति जानति गात् गातिः गात् अधस्मा स्मानः नो मघवन् चर्कृतात् मघवन्दितिः मघवन् चर्कृतादित् इन्मा मानाः नो मघेपा निश्शपि मघेपेति मघा इव निश्शपि परादाः दा इति दाः स त्वम् त्वन्नाः नजिन्द्र इन्द्रसूर्ये सह सो अप्सः नागास्त्वे अप्सित्यपसो अनागास्त्व आभाज अनागास्त्व इत्यानागाः त्वे आभाज भज जीवशंसयति जीवशंसे मान्तहराम् अन्ताराम् भुजमारीरिषः आरीरिषः रीरिषो नः दिदिश इति दिदिशः नः श्रद्धीतम् ते महत इन्द्रियायेति इन्द्रियाय अधा मन्ये श्रत्ते ते अस्मा अधाय वृषा चोदस्व महते धनायेति धनाय मानाः नो अकृते पुरुहूत योनौ पुरुहूतेति पुरुहूत यो नाविन्द्र क्षुद्ध्यभ्यो वयाः क्षुद्ध्यभ्य इति क्षुद्ध्याद्भ्यः वया आसुतिन्द्र आह आसुतिमित्या आसुतिम् दा इति दाः मानाः नो बधीरिन्द्र मा पराहदाः धामा मानाः नः प्रिया भोजानानि प्रमोषीः मोषीरितिः मोषीः आण्डामा मानाः नो मघवन् मघवन्निति मघवन् शक्रनिः निर्भेत् भेद्मा मानाः नः पात्रा भेत् भेत्सहदा आनुषानीति सह जा आनुषानि अर्वाङ्गेः एहि सोमः कामम् सोमकाममिति सोमकामम् त्वाहुः आहुरयम् सुतस्तस्य पिबा मदायेति मदाय उरुव्यच आजठरे उरुव्यचायत्योरुव्यच आह जठर आवृहस्व वृषस्व पितेव नः पितेवेति पिता इव न शृणिः हूयमानः इति हूयमानः चन्द्रमा अप्स्वा अन्तः अप्स्वित्यपुसु अन्तरासु पर्णः आसूपर्णः सुपर्णो धावते सुपर्णजति सुपर्णः धावते दिवीति नवाः वो हिरण्यनेमयः पदम् हिरण्यनेमय इति हिरण्यनेमयः पदम् विन्दन्ति विद्युतः विद्युतो वित्तम् विद्युत इति विद्युतः वित्तम् मे अस्य रोदसी इति रोदसी अर्थमित् ईद्वै वा उ अर्थिनाः ऊङ्गित्यो अर्थिन आजाय जुहुपते युवते पतिमिति पतिम् तुञ्जाते वृष्ट्यम् तुञ्जाते इति तुञ्जाते वृष्ट्यम् पयः परिदाय रसम् परिदायेति परिदाय रसम् दुहे वित्तम् मे अस्य रोदसी मो इति मो सुदेवाः देवा अधस्वाः स्वा अरव अवः पादिदिवः दिवस्परि मा सोम्यस्य शम्भुवाः शम्भुवः शूने शम्भुव इति शम्भुवाः शूने कदा चन वित्तम् मे अस्य रोदसी यज्ञम् पृच्छाम्यवमम् सः तद्धूतः दूतो विवोचति वोचतीति वोचति क्वा
ऋतम् पूर्व्यम् पूर्व्यम् गतम् गतम् कः कस्तत् तद्बिभर्ति बिभर्ति नूतनः नूतनो वित्तम् वित्तम् मे अस्य रोदसी अमीये अमीयित्यमी ये देवाः देवास्थन स्थनत्रिषु त्रिष्वारोचने आरोचने रोचने दिवः दिवयति दिवः तद्वाः वरुतम् ऋतम् कत् कदृतम् अनृतम् क्व प्रत्ना प्रत्नावाः व आहूतिः आहूतिर्वित्तम् आहोतिरित्याहूतिः वित्तम् मे अस्य रोदसी कद्वाः वरुतस्य ऋतस्य धर्नसि धर्नसि कत् कद्वरुहनस्य वरुहनस्य चक्षाणम् चक्षाणमिति चक्षाणम् तदर्यम् नः अर्यम् नो महः महस्वथा पचाति अतिक्रामेव क्रामेव दूढ्याः दूढ्यो वित्तम् दुर्ध्या अजिति दुहोध्याः वित्तम् मे अस्य रोदसी अहम् सः सो अस्मि अस्मि यः यः पुरा पुरा सुते सुते वदामि वदामि काणी चित् चितिति चित् तम् मा व्यन्ति व्यन्त्याध्याः आध्यो ओ वृकाः आध्या अयित्याध्याः वृको न तृष्णदम् तृष्णदम् मृगम् तृष्णदमिति तृष्णजम् मृगम् वित्तम् वित्तम् मे अस्य रोदसी सम्मा मा तपन्ति तपन्त्यभिताः अभितः सपत्नीरिव सपत्नीरिव पर्शावः सपत्नीरिवेति सपत्नीः इव पर्शाव इति पर्शावः मूषो न शिष्णा शिष्णावि व्यादन्ति अदन्ति माध्याः आध्यस्तोतारम् आध्या अयत्याध्याः स्तोतारम् ते शतक्रतो वित्तम् शतक्रतो इति शतक्रतो वित्तम् मे अस्य रोदसी अमीये अमीयत्यपि ये सप्त सप्त रश्मजाः रश्मजस्तत्र तत्र आहवे मे नाभिः नाभिरातहत आततेत्यातात त्रितस्तत् तद्वेद वेदाप्त्यः आप्त्यः सः सदा आमित्वाय जामित्वाय रेभति जामित्वायेति जामित्वाय रेभति वित्तम् वित्तम् मे अस्य रोदसी अमीये अमीयित्यमी ये पञ्चोक्षणाः उक्षणो मध्ये तस्थुः तस्थुर्महः महो दिवः दिवयति दिवः देवत्रानु देवत्रेति देवत्रा नु प्रवाच्यम् प्रवाच्यम् सद्धीचीनाः प्रवाच्यमिति प्रवाच्यम् सद्धीचीनानि इव आवृतुः वावृतुर्वित्तम् ववृतुरिति ववृतुः वित्तम् मे अस्य रोदसी सुपर्णा एते सुपर्णा इति सुपर्णाः एत आसते आसते मध्ये आरोधाने आरोधाने दिवः आरोधानजत्यारोधाने दिवयति दिवः ते सेधन्ति पथः पथो वृकम् वृकम् तरन्तम् तरन्तम् यह्वतीरपः अपो वित्तम् वित्तम् मे अस्य रोदसी न व्यन्तत् तदुख्यम् मुख्यम् हितम् हितम् देवासः देवासः सुप्रवाचरम् सुप्रवाचरमिति सुप्रवाचरम् ऋतमर्षन्ति हर्षन्ति सिन्धावः सिन्धावः सत्यम् सत्यम् तातान सूर्याः ततानेति ततान सूर्यो वित्तम् वित्तम् मे अस्य रोदसी अग्ने तव त्यदुख्यम् उख्यम् देवेषु देवेष्वस्ति अस्त्याप्यम् आप्यमित्याप्यम् सनाः नः सप्तः सप्तोपानुष्वत् मनुष्वता देवान् आदेवान् देवान् यक्षि विदुष्टारः विदुष्टारो वित्तम् विदुस्तारयति विदुस्तारः वित्तम् मे अस्य रोदसी सप्तो होता मनुष्वता देवान् आदेवान् देवान् अच्छा विदुष्टारः विदुस्तारयति विदुस्तारः
अग्निर्हव्या हव्या सुषोदति सुषोदति देवः सुषोदतीति सुषोदति देवो देवेषु देवेषु मेधीरः मेधीरो वित्तम् वित्तम् मे अस्य रोदसी ब्रह्मा आकृणोति कृणोति वरुणः वरुणो गातुविदम् गातुविदन्तम् गातुविदमिति गातुविदम् तमीमहे ईमह इति ईमहे व्योर्नोति ऊर्नोति हृदा हृदा मतिम् मतिर्नव्याः नव्यो जायताम् जायतामृतम् ऋतम् वित्तम् वित्तम् मे अस्य रोदसी आसौ यः पन्थाः पन्थाः आदित्यः आदित्यो दिवि दिवि प्रवाच्यम् प्रवाच्यम् कृतः प्रवाच्यमिति प्रवाच्यम् कृत इति कृतः न सः स देवाः देवा अतिक्रमे अतिक्रमेतम् अतिक्रमयत्यतिक्रमे तम् मर्तासः मर्तासो न पश्यथ पश्यथ वित्तम् वित्तम् मे अस्य रोदसी ऋतः कूपे कूपे वाहितः अवाहितो देवान् अवाहितयत्यवहितः देवान् हवते हवत ऊतजे ऊतजजित्यूतजे तच्छुश्राव शुश्राव बृहस्पतिः बृहस्पतिः कृण्वन् अम्होरणादुरु गुरुवित्तम् वित्तम् मे अस्य रोदसी अरुणो मा सकृत्वृकाः वृकः कथा कथा यन्तम् तदर्श हि हीतिः उज्जीहीते जिहीते निचाय्य तष्टे एव निचाय्येति निचाय्य तष्टे एव पृष्ट्यामयी तष्टेवेति तष्टा इव पृष्ट्यामयी वित्तम् पृष्ट्यामयीति पृष्टि आमयी वित्तम् मे अस्य रोदसी येनाङ्गूषेण वयमिन्द्रावन्तः इन्द्रावन्त इति इन्द्रावन्तः अभिश्याम श्याम वृजने सर्वः वीराः सर्वा वीरा इति सर्ववीराः तन्नो मित्रो वरुहता मामहन्तामते सिन्धुः पृथिवी उतद्यौः इन्द्रम् मित्रम् वरुहनमग्निम् अग्निमूतये ऊतये मारुतम् शर्धाः शर्धो अदितिम् हवामः इति हवामहे रथन्न न दुर्गात् वासवः दुर्गादिति दुर्गात् वसवः सुदानवो विश्वस्मात् सुदानवकिते सुदानवः विश्वस्मान्नः नो अंहसः अंहसोनिः निष्पीवर्तन विवर्तनेति विवर्तन त आदित्याः आदित्या आगत गता सर्वता आतले भूता सर्वता आतले इति सर्वता आतले भूतले एवाः देवा वृत्रतोर्येषु शम्भुवाः वृत्रतोर्येष्विति वृत्रतोर्येषु शम्भुव इति शम्भुवः प्रसन्न दुर्गाद्वासवस्वदानवो विश्वस्मान्नो अंहसो निष्पिः वर्तन अवन्तु नः पितराः सुप्रवाचनाः सुप्रवाचना उत सुप्रवाचना इति सुप्रवाचनाः उत देवी देवपुत्रे देवी इति देवी देवपुत्रे ऋतावृधा देवपुत्रे इति देवपुत्रे ऋतवृधे त्रृतवृधा प्रथन्न दुर्गाद्वासवस्वदानवो विश्वस्मान्नो अंहसो निष्पिः वर्तन न राशंसम् वाजिनम् वाजयन्निह यः क्षयद्वीरम् भूषणम् क्षयद्वीरमिति क्षयद्वीरम् भूषणम् सुम्नैरीमहे ईमः इति ईमहे रथन्न दुर्गाद्वासवस्वदानवो विश्वस्मान्नो अंहसो निष्पिः वर्तन बृहस्पते सदमित् इन्नाः न सुगम् कृधि सुगमिति सुगम् प्रदिशम् संयोः यत्ते ते मनुर्हितम् तत् मनुर्हितमिति मनोहितम् तदीमहे ईमः इति ईमहे प्रसन्न दुर्गाद्वासवस्वदानवो विश्वस्मान्नो अंहसो निष्पिः वर्तन इन्द्रम् कुत्सो वृत्रहनम् शचीपतिम्
वृत्रहनमिति वृत्रहनम् शचीपतिम् काटे शचीपतिमिति शचीपतिम् काटे निबाआढः निबाआढ ऋषिः निबाआढ इति निबाआढः ऋषिरह्वत् अह्वदूतये ऊतयेत्यूतये रथन्न दुर्गात्वः सपस्वता नभो विश्वस्मान्नो अम्हासो निष्पिः वर्तना देवैर्नाः नो देवी देव्यतीतिः अतीतिर्ने निपातु पातु देवः देवस्त्राता त्रातात्राहायता राजतामप्रायुच्छन् अप्रायुच्छन्नित्यप्रयुच्छन् तन्नो मित्रो वरुहनो वामहन्तामदेतिः सिन्धुः पृथिवी उदद्यौः यज्ञो देवानाम् प्रति प्रत्येति एति सुम्नमादित्यासः आदित्यासो भवाता मृळयन्ताः मृळयन्त इति मृळयन्ताः आवाह ओर्वाची अर्वाची सुमतिः सुमतिर्वः वृत्यात् सुमतिरिति सुमतिः वृत्यादम्होः अम्होश्चित् चेत्या या वारिवो वित्तारा वरिवो वित्तरा सत् वरिवो वित्तरेति वरिवो वित्तहरा असदित्यसात् उपानः नो देवाः देवा अवासा अवसा कहवन्तु आगहवन्तु कवन्त्वङ्गीरसाम् अङ्गीरसाम् सामाभिः सामाभिस्तूयमानाः सामाभिरिति सामभिः स्तूयमाना इति स्तूयमानाः इन्द्र इन्द्रियैः इन्द्रियैर्मरुताः मरुतो मरुद्भिः मरुद्भिरादित्यैः मरुद्भिरिति मरुद्भिः आदित्यैर्नाः नो अदितिः अदितिः शर्मा यंसत् यंसदिति यंसत् अन्नाः न इन्द्राः इन्द्रस्तत् तद्वरुणः वरुणस्तत् तदग्निः अग्निस्तत् तदर्यमा अर्यमा तत्साविता सविता चनाः चनो ओधात् धातिति धात् तन्नो मित्रो वरुणो वामहन्तावदेतिः सिन्धुः पृथिवी उदद्यौः इन्द्राग्नि चित्रतापः इन्द्राग्नि इति इन्द्राग्नि चित्रतापो रथाः चित्रतापजिति चित्रतापः रथो वामभिविश्वानि विश्वानि भुवनानि चष्टे चष्ट इति चष्टे तेनायातम् यातम् सरथम् तस्थिवांसा सरथमिति सरथम् तस्थिवांसाथ तस्थिवांसेति तस्थिवांसा अथा सोमस्य पिबतम् सुतस्येति सुतस्य यावदिदम् इदम् भुवानम् विश्वमस्ति अस्त्योरुव्यचा वरिमता उरुव्यचेत्योरुव्यचा वरिमता गभीरमिति गभीरम् तावाङ् अयम् पातावे सोमाः सोमो अस्तु अस्त्वरम् अर्हमिन्द्राग्नि मनासे इन्द्राग्नि इति इन्द्राग्नि मनासे युवभ्यामिति युवाभ्याम् चक्राथे इति चक्राथे हि सध्या नाम भद्रम् सध्रीचीना वृत्रहना उत वृत्रहनाविति वृत्रहनौ उतस्थाः स्थगिति स्तः ताविन्द्राग्नि सध्यम् च इन्द्राग्नि इति इन्द्राग्नि सध्यम् च निषद्या वृष्णाः निसद्येति निसद्य वृष्णः सोमस्य वृषणा वृषेथामिति वृषेथाम् समृद्धेष्वग्निषु विद्धेषु अग्निष्वा आनजाना यतस्रुः च बर्हिः यतस्रुचेति यतस्रुः च बर्हिरु तिस्तिराना ॐगित्यो तिस्तिरानेति तिस्तिराना तीव्रैः सोमैः परिषिक्तेभिरिति परिषिक्तेभिः अर्वागेन्द्राग्नि इन्द्राग्नि सौमनसाय इन्द्राग्नि इति इन्द्राग्नि सौमनसाय जातमिति जातम्
यानि इन्द्राग्नि इन्द्राग्नि चक्रतुः इन्द्राग्नि इति इन्द्राग्नि चक्रतुर्वीर्याणि वीर्याणि यानि यानि रूपाणि रूपाण्युत उत वृष्ण्यानि वृष्ण्यानीति वृष्ण्यानि यावाम् वाम् रत्नानि रत्नानि सख्या सख्या शिवानि शिवानि तेभिः तेभिः सोमस्य सोमस्य पिबतम् सुतस्य सुतस्येति सुतस्य यदब्राहवम् अब्रावम् प्रथमम् वाम् वृणानः वृणानो ओयम् अयम् सोमाः सोमो असूरैः असूरैर्नः नो विहव्याः विहव्यजति विहव्याः ताम् सत्याम् श्रद्धामभि अभ्याहि आहि जातमथ सोमस्य पिबतम् सुतस्य इन्द्राग्नि इन्द्राग्नि मदथः इन्द्राग्नि इति इन्द्राग्नि मदथ स्वे दुरोणे यत् यद्ब्रह्मणि राजहनि वा यदत्रेति यदत्र अतः परिः वृषणावाहि आहि हि जातमथ अथ सोमस्य पिबतम् सुतस्य इन्द्राग्नि इन्द्राग्नि यदोषो इन्द्राग्नि इति इन्द्राग्नि यदोषु तुर्वशेषु यद्दृह्युषु दृह्यश्वनोषु अनोषु पूरुषु स्थयति स्थः अतः परिवृषणावाहि जातमथा सोमस्य पिबतम् सुतस्य इन्द्राग्नि इन्द्राग्नि अवमस्याम् इन्द्राग्नि इति इन्द्राग्नि अवमस्याम् पृथिव्याम् मध्यमस्याम् परमस्याम् उतस्थः स्थयति स्थः अतः परिवृषणावाहि जातमथा सोमस्य पिबतम् सुतस्य यदिन्द्राग्नि परमस्याम् पृथिव्याम् मध्यमस्याम् उतस्थः अतः परिवृषणावाहि जातमथा सोमस्य पिबतम् सुतस्य यदिन्द्राग्नि इन्द्राग्नि दिवि इन्द्राग्नि इति इन्द्राग्नि दिविष्ठः स्थो यत्पृथिव्याम् यत्पर्वतेष्वोषाधीषु ओषाधीष्वप्सु अप्सित्यपसु अतः परिवृषणावाहि जातमथा सोमस्य पिबतम् सुतस्य यदिन्द्राग्नि इन्द्राग्नि उदिता इन्द्राग्नि इति इन्द्राग्नि उदिता सूर्यस्य उदितेत्युदिता सूर्यस्य मध्ये दिवः स्वधजा मातजे एथे इति मातजे एथे अतः परिवृषणावाहि जातमथा सोमस्य पिबतम् सुतस्य एवेन्द्राग्नि इन्द्राग्नि पपिवांसा इन्द्राग्नि इति इन्द्राग्नि पपिवांसा सुतस्य पपिवांसेति पपिवांसा सुतस्य विश्वास्मभ्यम् सञ्जायतम् जगतम् धनानीति धनानि तन्नो मित्रोवरुणो मामहन्तामदेतिः सिन्धः पृथिवी उतद्यौः विः अख्यम् मनसा वस्या इच्छन्निन्द्राग्नि ज्ञासः इन्द्राग्नि इति इन्द्राग्नि ज्ञास उत वा सजातानिति सजातान् अन्या युवत् प्रभातिरस्ति प्रभातिरिति प्रभातिः अस्ति मह्यम् सः धिजम् वाजयन्तीमदक्षम् वाजयन्तीमिति वाजयन्ती अदक्षमित्यः दक्षम् अश्रावम् हि भूरिदावत्तरेति भूरिदावत्तरा वाम् विदा आमातुरिति विजा आमातुः उत वाघ स्यालादिति स्यालात् अथा सोमस्य प्रजाति युवभ्याम् युवभ्यामिन्द्राग्नि युवभ्यामिति युवाभ्याम् इन्द्राग्नि स्तोमम्
इन्द्राग्ने इतीन्द्राग्ने स्तोमम् जनयामि नव्यमिति नव्यम् माच्छेद्म रश्मीन् रश्मीङ्गृति इति नाधामानाः पितॄणाम् शक्तिरानुयच्छामानाः अनुयच्छामाना इत्यानुयच्छामानाः इन्द्राग्निभ्यामिति इन्द्राग्नेभ्याम् कम् वृषाणः वृषाणो मदन्ति ता हि ह्यद्री धिषणायाः अद्रि इत्यद्रि धिषणाया उपस्थयत्युपास्थे युवाभ्याम् देवी धिषणामदाय मदायेन्द्राग्नि इन्द्राग्नि सोमम् इन्द्राग्नि इतीन्द्राग्नि सोमामुशति सुनोतीति सुनोति तावश्विना भद्रहस्ता भद्रहस्तेति भद्रहस्ता सुपानी आधा आवतम् सुपानी इति सुपानी आधा आवतम् तावतम् मधूना पृङ्क्तमप्सुत्यपसु युवामिन्द्राग्नि वसूनः इन्द्राग्नि इति इन्द्राग्नि वसूनो विभागे विभागयते विभागे तपस्तहमा शुश्रव तपस्तमेति तपहर्तामा शुश्रव वृत्रहत्यजते वृत्राहत्ये आसद्य बर्हिषि आसद्येत्यासद्य बर्हिषि यज्ञे अस्मिन् चर्षणि चर्षणि इति चर्षणि मादयेथाम् सुतस्येति सुतस्य प्रचर्षणेभ्यः प्रतनाहवेषु चर्षणेभ्य इति चर्षणेभ्यः प्रतनाहवेषु प्रतनाहवेषु पृथिव्या रिरिचाथे दिवः रिरिचाथे इति रिरिचाथे दिवश्च चेति च प्रसिन्धुभ्यः सिन्धुभ्य इति सिन्धुभ्यः गिरिभ्यो महित्वा गिरिभ्य इति गिरेभ्यः महित्वा महित्वेति महित्वा प्रेन्द्राग्नि विश्वा इन्द्राग्नि इति इन्द्राग्नि विश्वा भुवनाति अन्येत्यन्या भरतम् शिक्षातम् वज्रबाहु अस्मान् वज्रबाहु इति वज्रबाहु अस्मान् इन्द्राग्नि अवतम् इन्द्राग्नि इति इन्द्राग्नि अवतम् शतीभिरिति शतीभिः इमे नो ते रश्मजाः सूर्यस्य येभिः सपित्वम् पितराः सपित्वमिति सपित्वम् पितरो नः न आसन्नित्यासन् पुरन्दरा शिक्षातम् पुरन्दरेति पुरन्दरा शिक्षातम् वज्रहस्तास्मान् वज्रहस्तेति वज्रहस्ता अस्मान् इन्द्राग्नि अवतम् भरेष्विति भरेषु तन्नो मित्रो वरुणो वामहन्तामदेति सिन्धुः पृथिवी उदद्यौः ततम् मे अपस्तत् तदुदायते ऊङ्गित्यो तायते पुनः स्वादिष्ठा पुनरिति पुनः स्वादिष्ठा धीतिरुचथाय शस्यत इति शस्यते अयम् समुद्र इह विश्वदेव्यः स्वाहा आकृतस्य विश्वदेव्य इति विश्वदेव्यः स्वाहा आकृतस्य स्वाहा आकृतस्येति स्वाहा आकृतस्य समो तृप्नुत ओङ्गित्यो तृप्नुतरभवः प्रभव इत्यभवः आभोगजम् आभोगजमित्या आभोगजम् प्रयत् यदिच्छन्ताः इच्छन्त ऐतनापाकाः अपाकाः प्राञ्चाः प्राञ्चोपम केचित् चिदापजाः आपयजत्यापजाः सौधन्वनासश्चरितस्य भूमना गच्छत
अगच्छत सवितुः सवितुर्दाशुषाः दाशुषो गृहम् गृहमिति गृहम् तत्साविता सवितापाः गोमृतत्वम् अमृतत्वमासूपत् अमृतत्वमित्यामृतत्वम् आसूपत् असुपतगोह्यम् अगोह्यम् यच्छ्रवयन्तः श्रवयन्त ऐताना ऐतरेत्यैताना यञ्चीत् चिच्छमसम् चमसमसूरस्य असूरस्य भक्षाणम् भक्षाणमेकम् एकम् सन्तम् सन्तः अकृणुता चतुर्भजम् चतुर्भजमिति चतुर्भजम् विष्वीषमे शमै तरणित्वेन बाघताः तरणित्वेनेति तरणीत्वेन बाघतो मर्ता आसः सन्ताः सन्तो अमृतत्वम् अमृतत्वमा आनशुः अमृतत्वमित्यामृतत्वम् आनशुरित्या आनशुः सौधन्वना ऋभवाः ऋभवः सूरः रक्ततः सूरः चक्षसः संवत्सरे सूराचक्षस इति सूरचक्षतः संवत्सरे समः पृच्छन्त अपृच्छन्त धीतिभिः धीतिभिः क्षेत्रमिववि क्षेत्रमिवेति क्षेत्रम् इव इमामुः मुमुस्तेजहनेन तेजानेनम् एकम् पात्रम् ऋभवो देहामानमिति देहामानम् उपस्तुता उपस्तुताः उपमम् नाधामानाः उपममित्युपमम् नाधामाना अमर्त्येषु श्रवा इच्छमानाः इच्छमाना इति इच्छमानाः मनीषामन्तरिक्षस्य नृभ्यः सृजेव नृभ्य इति नृभ्यः सृजेव घृतम् सृजेवेति श्रुता इव घृतम् जुहवाम विद्मनेति विद्मना तरणित्वेति तरणीत्वा ये पितुरस्य अस्य षष्ठिरऋभवाः ऋभवो वाजमर्हन् दिवो रजाः रज इति रजाः ऋभुर्नाः नजेन्द्राः इन्द्रः शवसा नवीजान् ऋभुर्वाजेभिर्वसुभिः वसोभिरिति वसुभिः वसुर्दरिः ददिरिति ददिः युष्माकम् देवा अवसाहानि प्रिये येभिः अभितिष्ठेम पृत्सुतिरसुन्वतामित्यसुन्वताम् निश्चर्माणः चर्माणरभवः ऋभवो गामाविंशतसम् वत्सेन असृजता मातरम् पुनरिति पुनः स्वपस्य जा नरः स्वपस्यजेति सु अपस्यजा नरो जिव्री जिव्री इति जिव्री युवा आना पितरा अकणोतनेत्यः कणोतन वाजेभिर्नः नो वाचा सातौ वाचा सातावविद्धि वाचा साताविति वाचा सातौ अविद्धभुवान् इन्द्रभुमानित्यभुमान् चित्रमादर्शि दर्शि राधाः राध इति राधाः तन्नो मित्रो वरो नो वामहन्तामदेतिः सिन्धुः पृथिवी उदद्यौः रक्षन् रथम् सुकृतम् विद्मनापासः सुकृतमिति सुकृतम् विद्मनापासस्तक्षन् विद्मनापासकिति विद्मना आपसः तक्षन् हरि इन्द्रवाहा हरि इति हरि इन्द्रवाहा वृषन् वसो इन्द्रवाहेति इन्द्रवाहा वृषन् वसो इति वृषन् वसो तक्षन् पितृभ्याम् ऋभवाः पितृभ्यामिति पितृभ्याम् ऋभवो युवद्वजाः वजस्तक्षन् वत्साय मातरम् सचाभुवमिति सचाभुवम् आनाः नो यज्ञाय तक्षत ऋभुमद्वजाः ऋभुमदित्युभुमत् वजः क्रत्वे दक्षाय सुप्रजावहति विषम्
सुप्रजापातीमिति सुप्रजापाती इषमितीशम् यथा क्षयाम सर्वः वीरजा विशा सर्वः वीरयेति सर्वः वीरजा विशा तत् तन्नाः नः श्रद्धायुधासथा धासथासु स्विन्द्रियम् इन्द्रियमिति इन्द्रियम् आदक्षत रक्षत सातिमस्मभ्याम् रभवः सातिम् रथाय सातिमर्वाते नर इति नरः सातिन्नाः नो जैत्रीम् सम्माहेत महेत विश्वः जामिमजामिम् प्रतानासु सक्षणिमिति सक्षणिम् भक्षणमिन्द्रम् इन्द्रमाहूवे हुव ऊतया ऋभोन्वाजान् मरुतः सोमः पीतज इति सोमः पीतजे उभा मित्रावरुणा नूनमश्विना ते नाः नो हिन्वन्तु सातये धिये जिष इति जिषे भराय शिशातु सातिम् समर्यजिद्वाजाः समर्यजिदिति समर्यजित् वाजो अविष्टो तन्नो मित्रो वरुणो मामहन्तामतीतिः सिन्धुः पृथिवी उतद्यौः ईळे द्यावा पृथिवी पूर्वचित्तजे द्यावा पृथिवी इति द्यावा पृथिवी पूर्वचित्तजेऽग्निम् पूर्वचित्तज इति पूर्वचित्तजे अग्निम् घर्मम् सुरुचम् यामन् सुरुचमिति सुरुचम् यामन्निष्टजे इष्टज इति इष्टजे याभिर्भरे कारमंशाय जिन्वाथस्ताभिरुषु ओङ्गित्यो ऊतिभिरश्विना अश्विना आगहतम् गतमिति गतम् युवोर्दानाय सुभरा असश्चताः सुभरा इति सुभराः असश्चतो रथमातस्थुः तस्थुर्वचसन् न मन्ताव इति मन्तहवे याभिर्ध्यजाः धियोपाथः कर्मन्निष्टजे इष्टजे ताभिरुषुभूतिभिरश्विना गहतम् युवन्तासाम् दिव्यस्य प्रशासहने विशाम् प्रशासनगिति प्रशासहने विशाम् क्षयथो अमृतस्य मज्मनेति मज्मना याभिर्धेनुमस्वा पिन्वाथो ताभिरोषभूतिभिरश्विना गहतम् याभिः परिज्मा तनहयस्य परिज्मेति परिज्मा तनहयस्य मज्मना द्विमाता द्विमातेति द्विमाता तूर्षु तरणिर्विभूषहति विभूषतीति विभूषहति याभिस्त्रिमन्तुरभावत् त्रिमन्तुरिति त्रिमन्तुः अभावद्विचक्षणस्ताभिः विचक्षणगिति विचक्षणः ताभिरुषु ऊतिभिरश्विना गतम् याभिरेभम् निवृतम् सितम् निवृतमिति निवृतम् सितमभ्यः अभ्यवत् अभ्यजित्यतभ्यः वन्दनमैरायतम् ऐरायतम् स्वाहा स्वर्दृशे दृश इति दृशे याभिः कन्वम् प्रसिषा आसन्तमावहतम् सिषा आसन्तमिति सिषा आसन्तम् आवातम् ताभिरोषभूतिभिरश्विना गहतम् याभिरन्तकम् जसामानमारहणे
आरहणे भुज्युम् आरहणयित्या अरहणे भुज्युम् याभिरव्यथिभिः अव्यथिभिर्जिजिन्वथुः अव्यथिभिरित्यव्यथिभिः जिजिन्वथुरिति जिजिन्वथुः याभिः कर्कन्धुम् वय्यम् च जिन्वथः जिन्वथस्ताभिः ताभिरोषभूतिभिरश्विनागहतम् याभिः श्रुतन्तिम् धनसाम् सुशंसदम् धनसामिति धनसाम् सुशंसदम् तप्तम् सुशंसदमिति सुसंसदम् तप्तम् घर्ममोम्यावन्तम् ओम्यावन्तमत्रहजे ओम्यावन्तमित्योम्यावन्तम् अत्रायजित्यत्रहजे याभिः पृष्णेगुम् पुरुगुत्सम् पृष्णेगुमिति पृष्णेगुम् पुरुगुत्समावहतम् पुरुकुत्समिति पुरुकुत्सम् आवातन्ताभिः ताभिरोषभूतिभिरश्विनागहतम् याभिः शचीभिर्वृषणा परावृजम् परावृजमिति परावृजम् प्रान्धम् अन्धम् श्रोणम् चक्षास एतावे कृतः कृत इति कृतः याभिर्वर्तीकान् वर्तीकाम् ग्रसिताममञ्चतम् ताभिरोषभूतिभिरश्विनागहतम् याभिः सिन्धुम् मधोमन्तमसश्चतम् मधोमन्तमिति मधोमन्तम् असश्चतम् प्रतिष्ठम् याभिरजरौ अजरापजन्वतम् अजिन्वतमित्यजिन्वतम् याभिः कुत्सम् श्रुतर्यम् नर्यमावहतम् आवादन्ताभिः ताभिरोषभूतिभिरश्विनागहतम् याभिर्विष्पलाम् धनसामिति धनसाम् अथर्व्यम् सहस्रामील आजौ सहस्रामील इति सहस्रमीले आजावजिन्वतम् अजिन्वतमित्यजिन्वतम् याभिर्वशम् अश्व्यम् प्रेणिमावहतम् आवादन्ताभिः ताभिरोषभूतिभिरश्विनागहतम् याभिः सुदानो औषिताय सुदानो इति सुदानो औषिताय वनिजे दीर्घश्रावसे मधो दीर्घश्रावतचिति दीर्घश्रावते मधुकोशाः कोशो अक्षारदित्यक्षारते कक्षीवन्तम् स्तोतारम् याभिरावहतम् आवादन्ताभिः ताभिरोषभूतिभिरश्विनागहतम् याभिरसाम् क्षोदासोऽद्नः पिपिन्वथोरनश्वम् याभिरथमावहतम् जिष इति जिषे याभिस्त्रिशोकाः त्रिशोका उसृजाः त्रिशोक इति त्रिशोकाः उसृजा उदाजातताभिः उदाजते आजहत ताभिरोषभूतिभिरश्विनागहतम् याभिः सूर्यम् पर्याथः पर्याथगिति पर्याथः परापति बन्धातारम् परापतीति परापति बन्धातारम् क्षैत्रापत्येष्वावहतम् क्षैत्रापत्येष्विति क्षैत्रपत्येषु आवातमित्यावहतम् याभिर्विप्रम् प्रभरद्वाजम् भरद्वाजमावहतम् भरद्वाजमिति भरद्वाजम् आवातन्ताभिः ताभिरोषभूतिभिरश्विनागहतम् याभिर्महामातिथिग्वम् अतिथिग्वम् काशोजुवम् अतिथिग्वमित्यातिथिग्वम् कशोजुवम् दिवोदासम् कशोजुवमिति कषजुवम् दिवोदासम् शम्बरहत्ये दिवोदासमिति दिवोदासम् शम्बरहत्य आवहतम् शम्बरहत्य इति शम्बरहत्ये आवहतमित्यावहतम् याभिः पूर्भिद्ये त्रसदस्युम् पूर्भिद्य इति पूर्भिद्ये त्रसदस्युमावहतम् आवहतन्ताभिः
ताभिरोषभूतिभिरश्विनागहतम् याभिर्वम्रम् वम्रम् विपिपादम् विपिपादमुपस्तुतम् विपिपादमिति विपिपादम् उपस्तुतम् कलिम् उपस्तुतमित्युपस्तुतम् कलिम् याभिः याभिर्वित्तदानिम् वित्तदानिम् दुवस्यथाः वित्तदानिमिति वित्तदानिम् दुवस्यथ इति दुवस्यथाः याभिर्व्यश्वम् व्यश्वमुत व्यश्वमिति वि अश्वम् उत पृथिमावहतम् आवातम् ताभिः ताभिरोषभूतिभिरश्विनागहतम् याभिर्नरा नरा शयवे शयवे याभिः याभिरत्राये अत्राये याभिः याभिः पुरा मनहवे मनहवे गातुमीशथुः ईशथुरितीशथुः याभिः शारीः शारीरादहतम् आजातम् स्योमारश्मजे स्योमारश्मजे ताभिः स्योमारश्मज इति स्योमारश्मजे ताभिरोषभूतिभिरश्विनागहतम् याभिः पठर्वा जठारस्य मज्मनाग्निः अग्निर्नादीदेत् अदीदेच्चितः चित इद्धः इद्धो अज्मन्ना येत्या याभिः शर्याहतम् शर्यातमबाधः अबाधो महाधने महाधने ताभिः महाधन इति महाधने ताभिरोषभूतिभिरश्विनागहतम् याभिरङ्गिरः अङ्गिरो मनसा निरन्यथाः निरन्यथोऽग्रम् निरन्यथ इति निरन्यथाः अग्रम् गच्छातः गच्छातो विवरे गो अर्णतः विवरयते विवरे गो अर्णस इति गो अर्णतः याभिर्मनुम् शूराभिषा इषा सभावहतम् सभावातम् ताभिः सभावातमिति समावहतम् ताभिरोषभूतिभिरश्विनागहतम् याभिः पत्नीर्विमदाय विमदायन्योहतुः विमदायेति विमदाय न्योहतुराघ न्योहतुरिति निऊहतुः आघ घवा वायाभिः याभिररुणीः अरुणीरशिक्षतम् अशिक्षतमित्यशिक्षतम् याभिः सुरासा ऊहतुः सुरासजिति सुरासे ऊहतुः सुदेव्यम् सुदेव्या अन्ताभिः सुदेव्या अमिति सुदेव्यम् ताभिरोषभूतिभिरश्विनागहतम् याभिः शन्ताति भवाथः शन्ताति इति शन्ताति भवाथो ददाशुषे भुज्युम् याभिः याभिरबाधः अबाधो याभिः याभिरध्रीगुम् अर्ध्रीगुमित्यध्रीगुम् ॐ यावहतीम् सुभराम् ॐ यावतीमित्योम् यावहतीम् सुभरामृतस्तुभम् सुभरामिति सुभराम् ऋतस्तुभम् ताभिः ऋतस्तुभमित्युतस्तुभम् ताभिरोषभूतिभिरश्विनागहतम् याभिः कृशानुमसहने असहने दुपस्यथाः दुपस्यथो जवे याभिः याभिर्यूनाः यूनो अर्वन्तमावहतम् आवातमित्यावहतम् मधुप्रियम् भारतः भरतो यत्सरड्भ्याः सरड्भ्यस्ताभिः सरड्भ्य इति सरड्भ्याः ताभिरोषभूतिभिरश्विनागहतम् याभिर्नरम् गोषुयुधम् दृशाह्ये गोषुयुधमिति गोषुयुधम् दृशाह्ये क्षेत्रस्य दसह्य इति दसह्ये क्षेत्रस्य साता तनहयस्य जिन्वाथ इति जिन्वाथः याभिरथान् रथाङ्गबाधः अबाधो याभिः याभिरर्वातः अर्वातस्ताभिः ताभिरोषभूतिभिरश्विनागहतम् याभिः कुत्सः वार्तुनेयम् आर्तुनेयम् शतक्रतो शतक्रतो इति शतक्रतो दुर्वीतिम् प्रभीतिमावहतम् आवातमित्यावहतम् याभिर्ध्वसन्तिम् पुरुषन्तिमावहतम्
पुरुसन्तिमिति पुरुसन्तिम् आवातन्ताभिः ताभिरोषभूतिभिरश्विनागहतम् अप्नस्वदेमश्विना अश्विना वाचम् वाचामस्मे अस्मे कृतम् अस्मेदित्यस्मे कृतन्नाः नो दस्रा दस्रा वृषणा वृषणा मनीषाम् मनीषामिति मनीषाम् अद्योत्येवहसे अवासेनि निह्वहये क्वयेवाम् वाम् वृधे वृधे च नो भवतम् वाजसातो द्युभिरक्तुभिः द्युभिरिद्युभिः अक्तुभिः परि अक्तुभिरित्यक्तुभिः परिपातम् पातमस्मान् अस्मानरिष्टेभिः अरिष्टेभिरश्विना अश्विना सौभागेभिः सौभागेभिरिति सौभागेभिः तन्नो मित्रो वरुणो मामहन्तामतेति सिन्धुः पृथिवी उतद्यौः हरिः ओम् इति प्रथमाष्टके सप्तमोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றுதான் இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ் சமஸ்கிருதம் மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ் சமஸ்கிருதம் தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விஷயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்கள் இதற்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய் ஜெய் சங்கரா.